नमो नमः ज्योत्स्नायै चन्द्ररूपिण्यै सुखायै सततं नमः स्वाहा कल्याणे प्रणतं वृद्धे सिद्धे कुर्मे नमो नमः नैऋत्यं भूप्रीतां लक्ष्मी सर्वाण्येते नमो नमः स्वाहा दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः स्वाहा अति सौम्यातिरुद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै नमो नमः स्वाहा હવે એક સાથે ત્રણ આહુતિ આવશે બહુ ધ્યાનથી સાંભળી અને આપવાની या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चैतन्य विधीयते नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु निद्रारूपेण